ओम शं शनैश्चराय नमः। श्री शनि कवचम। प्रिय भक्तों, श्री शनिदेव महाराज की कृपा दृष्टि प्राप्त करने के लिए शनि कवच का पाठ परम कल्याणकारी है। जो भी भक्त शनिदेव महाराज के इस पावन कवच को नियमित श्रद्धा और भक्ति के साथ में श्रवण करते हैं, उसके ऊपर शनिदेव की कृपा दृष्टि वर्षना प्रारंभ हो जाती है और उस जीवन के हर क्षेत्र में कामयाबी प्राप्त होने लगती है। जीवन के बड़ी से बड़ी मुसीबत, बड़ी से बड़ी समस्या, बड़े से बड़े रोगों और दुखों से छुटकारा पाने के लिए श्री शनि कवच का पाठ प्रत्येक प्राणी के लिए नित्य ही श्रवण करना चाहिए। यह महाशक्तिशाली कवच है। ज्योतिष शास्त्र में शनि ग्रह को कर्म फलदाता, पीड़ा, आयु, रोग, सेवा आदि का कारक माना गया है। शनिदेव भी मनुष्य को उनके कर्मों के आधार पर फल प्रदान करते हैं। ऐसे में कुंडली में शनि ग्रह की स्थिति मजबूत न होने से प्राणी के लिए बहुत सी बाधाओं का सामना करना पड़ता है। जिनकी कुंडली में शनि ग्रह का कोई भी दोष हो, उनको शनि कवच का नियमित रूप से अवश्य पाठ करना चाहिए। मान्यता है कि शनि कवच का रोजाना पाठ करने से व्यक्ति को उसके जीवन की बड़े से बड़ी बाधाओं से आसानी से छुटकारा मिल जाता है। शनि कवच का पाठ करने वाला प्राणी शनि की महादशा, अंतरदशा, शनि की अढ़ैया या साढ़े साती रोगों, कष्टों, आरूप प्रत्यारूप, आर्थिक हानि, शारीरिक एवं मानसिक पीड़ा आदि सभी से छुटकारा उसे प्राप्त हो जाता है और वह सुरक्षित हो जाता है। शनि कवच के पाठ नियमित करने से जीवन की बड़ी से बड़ी विपत्ति दूर हो जाती है और जीवन के हर क्षेत्र में प्राणी को कामयाबी मिलना प्रारंभ हो जाती है। तो आइए श्री शनि कवच के इस स्तोत्र को श्रवण करते हैं। ब्रह्मोवाच शृणध्वं ऋषयः सर्वे शनि पीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्चरः पातु भालं मे सूर्यनंदना नेत्रे छायात्मजः पातु पातु कर्णो यमानुजः नासाम्य वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कंठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षं पात्वसितत्सता नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु। शृणध्वं ऋषयः सर्वे शनि पीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ओम श्री शनैश्चरः पातु
भालं मे सूर्यनन्दन नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान् नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दन नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान् नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दन नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा
उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि
सुप्रीतस्तु सदासनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दन नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदासनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दन नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदासनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु शृणध्वं ऋष्यः सर्वे
शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दन नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दन नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दन नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा
स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान् नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दन नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान् नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दन नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि
रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा। जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु। शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासाम्यवैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षं पात्वसितत्सता। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा। जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु। शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासाम्यवैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षं पात्वसितत्सता। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं
न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितत्सता नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं
वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दन। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्य तत्सता। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजा। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठतो नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा। जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु। शृणध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दन। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वस्य तत्सता। नाभिं गृहपतिः पातु मन्दः पातु कटिं तथा। उरु ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दन। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजा। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठतो नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा। द्वादशाष्टमजन्मस्थ दोषान्नाशायते सदा। जन्मे लग्नास्थितान् दोषान् सर्वान्नाशयते प्रभु। शृणध्वं ऋषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरेरिदमनुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम् शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दन। नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः।
वक्षः पातु यमभ्राता कोक्षं पात्वसितत्सता नाभिं गृहपते पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान् नाशयते प्रभु शृणध्वं ऋष्यः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दना नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कोक्षं पात्वसितत्सता नाभिं गृहपते पातु मन्दः पातु कटिं तथा उरु ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दना इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजा व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनि अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठतो नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौर्यैर्यनिर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान् नाशायते सदा जन्मे लग्नास्थितान् दोषान् सर्वान् नाशयते प्रभु।